न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्यामि शरीरत्रयैर्रङ्गैर्विष्णुवाघोषतविभ्यासो देवहितं ददायो देवौ शान्तिरन्तरिक्षगो शान्ति पृथिवी। गोष्ठी चैव प्रबोधयेत्। विश्वसदाय भुवनधान्यमसे धेनुहे देवा प्रदाय त्वा ज्ञानाय त्वा दानाय त्वा गृहदावरोषितिमायुखे दानो देवो वः। ॐ हरि ओम तस् तस् तसः विष्णु विष्णु अते इत्यादि पूर्वसङ्कल्पः शीघ्रमस्तु। अते अमुक नाम गोत्रस्य प्राय नमः। ॐ श्रीमन्नादिश्वरदेवताभ्यो नमः।